આમ એક જ છે, મહિનામાં 2 વાર આવે. 15 आचमनीयं जलं समर्पयामि. शिवाय नमः. शर्करा स्नानं समर्पयामि. शर्करा स्नानान्ते शुद्धोदक स्नानं समर्पयामि. शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि. नमस्ते रुद्रमन्यव उतोतैखवे नमः. बाहुभ्यामुतते नमः. जाते रुद्रशिवा तनोरघोरा पापकाशी शते क्रोधे निषेर्जशल्यानां मुखा शिवो नः सोमना भव. नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो. बाहुभ्यां तव धन्वने नाते अगुंशोः पृच्यतां परुखा परुः. गन्धस्ते सोममवतो मदाय रसो अच्युतः. मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्. भगवते श्रीसाम्ब सदाशिवा भगवते श्रीसाम्ब सदा शिवाय नमः. महाभिषेकस्नानान्ते आचमनीयं जलं समर्पयामि. ॐ सदाशिवार्पणं भगवदुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्. भगवते श्रीसाम्ब सदाशिवाय नमः. मधुस्नानं समर्पयामि. मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि. शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि. ॐ अपागुं रसमुद्वयसगुं सोर्जे सन्तगुं समाहितम्. अपागुं रसस्य जो रसस्तम्भो
गृहाणाम्युतममुपयाम गृहीतो सेन्द्राय त्वाजुष्टं गृहाणाम्येखते योनिरिन्द्राय त्वाजुष्टतमं स्नानार्थं प्रतिगृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। पंचामृतस्नानं समर्पयामि। पंचामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अगुं शोनाते अगुं शोः पृच्छ्यतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युताः मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः शुद्धं यस्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। शुद्धोदकस्नां बलापहारिकां दिव्यां स्नादाः अथो जपिखुदिस्तवारे अस्मिन्निधेहि ताम् अवतत्य धनुष्वगुं सहस्राक्षशते क्रोधे निषेर्जशल्याव्योभिखक अहिश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचेः परासुव असौजस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेड इमहि असौजो वसर्पतिनीलग्रीवो विलोहितः ओतैनं गोपा अदृश्रन् नोदहार्जः सदृष्टो मृड